हरिः ओम। ओम श्री गुरुभ्यो नमः। हरिः ओम। नमः सर्वेभ्यः सर्वेषां हार्दं स्वागतम्। आदौ प्रार्थनां कुर्मः। अजन्निर्विकल्पं निराकारमेकं निरानन्दमानन्दमद्वैतपूर्णं परन्निर्गुणं निर्विशेषं निरीहं परब्रह्मरूपं गणेशं भजेम। गुरुरेव गतिर्गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरो। ज्ञानं देहि स्मृतिं देहि विद्यां देहि सरस्वती प्रतिष्ठां कवितां देहि शक्तिं शिष्य प्रबोधिकां वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णौ वन्दे जगद्गुरुं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। धन्यवादः सर्वेभ्यः। अद्य वयं नवमः श्लोकं पश्यामः। संजय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम्। संजय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम्। काकार तकार वकार मुक्त्वा इत्येव शकार वकार पार्थ महाप्राणमस्ति। ऐश्वरं रूपम् ऐश्वरम् इति भवति। मै अत्र शकार वकार भवति। इदानीं पदच्छेदः एवं संजयः उवाच इत्येव। एवम् उक्त्वा ततो राजन् महायोगेश्वरः हरिः दर्शयामास पार्थाय परमं रूपम् ऐश्वरम् इत्येव। अनन्तरम् अन्वयम् एवम् अस्ति। राजन् अत्र सम्बोधनमस्ति। राजन् महायोगेश्वरः हरिः एवम् उक्त्वा ततः परमम् ऐश्वरं रूपं पार्थाय दर्शयामास। एवम् अनन्तरं पदार्थः राजन् धृतराष्ट्र महायोगेश्वर योगेश्वरः अत्र महान् योगेश्वरः इति हरिः कृष्णः एवम् इत्थम् उक्त्वा कथयित्वा ततः पश्चात् परमम् उत्कृष्टम् ऐश्वरम् ईश्वरसम्बन्धिनं रूपम् आकारं पार्थाय अर्जुनाय दर्शयामास प्रदर्शितवान् इत्येव भवति। अनन्तरं तात्पर्यः धृतराष्ट्र महान् योगेश्वरः कृष्णः इत्थम् उक्त्वा पश्चात् स्वीयम् उत्कृष्टम् ईश्वरसम्बन्धिनम् आकारं पार्थाय प्रदर्शितवान् इत्येव। अनन्तरम् एवं यथोक्तप्रकारेण उक्त्वा ततः अनन्तरं राजन् धृतराष्ट्र महायोगेश्वरः महांश्च असौ योगेश्वरः च इति भवति। अनन्तरं हरिः नारायणः दर्शयामास दर्शितवान् पार्थाय अत्र पृथुसुताय परमं रूपं विश्वरूपम् ऐश्वरम् इति भाषा भवति। इदानीं श्लोकः
सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् राम राम एवं सॉरी एवं एवं उक्त्वा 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 ततः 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 राजन् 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 महेश्वरः महेश्वर महायोगेश्वरः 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 हरिः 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 दर्शयामास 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 पार्थाय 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 परमं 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 रूपम् रूपं रूपम् ऐश्वरम् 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 सञ्जय उवाच सञ्जय उवाच सञ्जय उवाच एवमुक्त्वा ततो राजन् एवमुक्त्वा ततो राजन् एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः महायोगेश्वरो हरिः महायोगेश्वरो हरिः दर्शयामास पार्थाय दर्शयामास पार्थाय दर्शयामास पार्थाय परमं रूपमैश्वरम् परमं रूपमैश्वरम् परमं रूपमैश्वरम् सञ्जय उवाच सञ्जय उवाच सञ्जय उवाच एवमुक्त्वा ततो राजन् एवमुक्त्वा ततो राजन् एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः महायोगेश्वरो हरिः महायोगेश्वरो हरिः दर्शयामास पार्थाय दर्शयामास पार्थाय दर्शयामास पार्थाय परमं रूपमैश्वरम् परमं रूपमैश्वरम् परमं रूपमैश्वरम् सञ्जय उवाच एवमुक्त्वा ततो राजन् सञ्जय उवाच एवमुक्त्वा ततो राजन् सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः महायोगेश्वरो हरिः महायोगेश्वरो हरिः दर्शयामास पार्थाय दर्शयामास पार्थाय दर्शयामास पार्थाय परमं रूपमैश्वरम् परमं रूपमैश्वरम् परमं रूपमैश्वरम् सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् दर्शयामास पार्थाय परमं रूपमैश्वरम् दर्शयामास पार्थाय परमं रूपमैश्वरम् सञ्जय उवाच
एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् अग्रिमश्लोकः मिलित्वा अस्ति द्वयमस्ति अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यतायुधम् दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवम् अनन्तौ विश्वतोमुखम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यतायुधम् दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवम् अनन्तौ विश्वतोमुखम् अत्र वक्त्र ककार तकार रेपात्र वक्त्र इति भवति अद्भु अत्र महाप्राणमस्ति भा महाप्राण द्य जानाति धा महाप्राणः अनन्तरं माल्य लकार यकार भवति धा महाप्राणः सर्वाश्चर्य शकार चकार अत्र अनुस्वरानन्तरं दकार अस्ति अतः नकार अत्र अनुस्वरानन्तरं वकारः अस्ति अतः अनुनासिकवकारः भवति ख महाप्राण शकार वकार इदानीं पदच्छेदः एवमस्ति प्रथमश्लोकः अत्र अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनं सर्वम् अत्र समस्तपदम् अस्ति अनेकदिव्याभरणं दिव्यानेकोद्यतायुधम् इति भवति अनन्तरं
दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवम् अनन्तं विश्वतो मुखम् इत्येव भवति। अनन्तरम् अन्वयः मिलित्वा अस्ति अत्र। अत्र तच्च रूपम् इत्येव पूर्वतनश्लोके अस्ति किल तदेव अत्र। अनन्तरम् अत्र अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणं दिव्यानेकोद्यतायुधं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवम् अनन्तं विश्वतो मुखम् इत्येव भवति। अनन्तरं पदार्थः अनेकवक्त्रनयनम् अत्र तच्च रूपं बहुमुखनेत्रम् इत्येव। अनन्तरम् अनेकाद्भुतदर्शनं विविधाश्च अत्र विविधाः च आश्चर्योपेत इति विविधाश्चर्योपेत अनेकदिव्याभरणं विविधा दिव्या अनेक आभरणम् अनन्तरं दिव्य अलङ्कारम् इति भवति। विविधा दिव्यालङ्कारम् अनन्तरं दिव्यानेकोद्यतायुम् अत्र बहु शस्त्रास्त्रम् इत्येव भवति। बहु शस्त्रास्त्रं बहु। अनन्तरं दिव्यमाल्याम्बरधरम् ओके दिव्यमाल्याम्बरधरम् अत्र लोकोत्तरमाला वस्त्रधारकम् इति। दिव्यगन्धानुलेपनं लोकोत्तरचन्दनानुलेपनम् इत्येव। सर्वाश्चर्यमयं सकलाद्भुतमयं देवं विराजमानम् अनन्तम् अन्तरहितम् अनन्तं विश्वतो मुखं सर्वतो वक्त्रं च इत्येव भवति। अनन्तरं तात्पर्यः भगवान् कृष्णः अर्जुनाय तादृशं स्वरूपं प्रदर्शयामास यस्मिन् बहूनि मुखानि नेत्राणि अद्भुतवस्तूनि दिव्याभरणानि लोकोत्तरशस्त्राणि च आसन् इत्येव। अनन्तरं तच्च स्वरूपं अत्यन्तं विस्मयकरं द्योतमानं व्याप्तं च आसीत् इत्येव भवति। अनन्तरम् अत्र अनेकवक्त्रनयनम् अनेकानि वक्त्राणि नयनानि च यस्मिन् रूपे तत् अनेकवक्त्रनयनम् इत्येव। अनन्तरम् अनेकाद्भुतदर्शनम् अनेकानि अद्भुतानि विस्मपकानि दर्शनानि यस्मिन् रूपे तत् अनेकाद्भुतदर्शनं रूपं तथा अनेकदिव्याभरणम् अनेकानि दिव्यानि आभरणानि यस्मिन् तत् अनेकदिव्याभरणं तथा दिव्यानेकोद्यतायुधं दिव्यानि अनेकानि अस्यादीनि उद्यतानि आयुधानि यस्मिन् तत् इति दिव्यानेकोद्यतायुधम् इत्येव दर्शयामास इति पूर्वेण सम्बन्धः भवति अत्र। अनन्तरं दिव्यमाल्याम्बरधरं दिव्यानि माल्यानि पुष्पाणि अम्बराणि वस्त्राणि च ध्रियन्ते येन ईश्वरेण तं दिव्यमाल्याम्बरधरम् इत्येव। अनन्तरं दिव्यगन्धानुलेपनं दिव्यं गन्धानुलेपनं यस्य तम् इत्येव दिव्यगन्धानुलेपनम् इति भवति। अनन्तरं सर्वाश्चर्यमयं सर्वाश्चर्यप्रायं देवम् अनन्तं न अस्य अन्तः अस्ति इति अनन्तः तं विश्वतो मुखं सर्वतो मुखम् इति भूतात्मत्वात् तं दर्शयामास अर्जुनः ददर्श इति अत्र वा अध्याह्रियते इत्येव भवति। अत्र अध्याहरणं करोति इत्येव। अनन्तरं एवं भाष्यमस्ति। अनन्तरं श्लोकः अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणं दिव्यानेकोद्यतायुधम्। राम राम भगिनी। अनेकवक्त्रनयनम् अनेकवक्त्रनयनम्
अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् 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 अनेकदिव्याभरणम् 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 दिव्यानेकोद्यतायुधम् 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 एवमेव अस्ति अनेकवक्त्रनयनम् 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 अनेकाद्भुतदर्शनम् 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 अनेकदिव्याभरणम् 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 दिव्यानेकोद्यतायुधम् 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 अनेकवक्त्रनयनम् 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 अनेकाद्भुतदर्शनम् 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 अनेकदिव्याभरणम् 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 दिव्यानेकोद्यतायुधम् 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 अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यतायुधम् अनेकदिव्याभरणम् दिव्यनेकोद्यतायुधम् अने दिव्यायुगम् हा, अनेकदिव्याभरणम् दिव्यानेकोद्यतायुधम् पुरुष। अनेकवक्त्रनयनम् अनेक्याद्भुतदर्शनम् अनेकाद्भुत अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यतायुधम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यतायुधम् भगिनी भगिनी अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यतायुधम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यतायुधम्
अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यतायुधम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यतायुधम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् प्रण आ, अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यतायुतम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यतायुतम् धा भा ध्वु महाप्राण ओके भगिनि ओके अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यतायुधम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यतायुधम् अग्रिमश्लोकः दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयम् देवम् अनन्तौ विश्वतोमुखम् भगिनी राम राम दिव्यमाल्याम्बरधरम् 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 दिव्यगन्धानुलेपनम् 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 सर्वाश्चर्यमयम् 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 देवम् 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 अनन्तम् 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 विश्वतोमुखम् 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 दिव्यमाल्याम्बरधरम् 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 दिव्यगन्धानुलेपनम् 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 सर्वाश्चर्यमयम् देवम् सर्वाश्चर्यमयम् देवम् सर्वाश्चर्यमयम् देवम् अनन्तौ विश्वतोमुखम् अनन्तौ विश्वतोमुखम् अनन्तौ विश्वतोमुखम् दिव्यमाल्याम्बरधरम् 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 दिव्यगन्धानुलेपनम् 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 सर्वाश्चर्यमयम् देवम् सर्वाश्चर्यमयम् देवम् सर्वाश्चर्यमयम् देवम् अनन्तौ विश्वतोमुखम्
अनन्तौ विश्वतो मुखम् अनन्तौ विश्वतो मुखम् दिव्यमाल्याम्बरधरम् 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 दिव्यगन्धानुलेपनम् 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 सर्वाश्चर्यमयं देवम् सर्वाश्चर्यमयं देवम् सर्वाश्चर्यमयं देवम् अनन्तौ विश्वतोमुखम् अनन्तौ विश्वतो मुखम् अनन्तौ विश्वतो मुखम् दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनम् दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनम् दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवम् अनन्तौ विश्वतोमुखम् सर्वाश्चर्यमयं देवम् अनन्तौ विश्वतो मुखम् सर्वाश्चर्यमयं देवम् अनन्तौ विश्वतो मुखम् दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवम् अनन्तौ विश्वतो मुखम् दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवम् अनन्तौ विश्वतो मुखम् दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवम् अनन्तौ विश्वतोमुखम् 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 दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं आश्चर्य देवम् सर्वाश्चर्यमयं देवम् अनन्तौ विश्वतोमुखम् दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवम् अनन्तौ विश्वतोमुखम् दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवम् सर्वाश्चर्यमयं देवम् सर्वाश्चर्य ओके सर्वाश्चर्यमयं देवम् शर्व नास्ति सा सरस्वती सा सर्वाश्चर्य
सर्यमयन् देवम् अनन्तौ विश्वतोमुखं दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनं सर्वैश्वर्यमयं देवम् अनन्तौ विश्वतोमुखम् विश्वतो दो नास्ति तकार अनन्तौ विश्वतोमुखम् ओके अग्रिमश्लोकः दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भासदृशी सा स्यात् भासस्तस्य महात्मनः दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भासदृशी सा स्यात् भासस्तस्य महात्मनः अतः सर्वं सकार सकार इति अस्ति पश्यतु भा महाप्राणः युग भवेद्यु इति भवति थि महाप्राणः भाः अत्र भा विसर्गानन्तरं सकार अस्ति अतः विसर्गस्य सकारः भवति भा महाप्राणः सदृ दृ एव सदृशी इति भा अत्रापि महाप्राणः अन्यत् नास्ति इदानीं पदच्छेदः एवम् अस्ति अत्र दिवि सूर्यसहस्रस्य समस्तपदं भवेत् युगपत् अत्र भवेत् युगपत् उत्थिता इति भवति युगपत् उत्थिता यदि भाः सदृशी सा स्यात् भासः तस्य महात्मनः इत्येव भवति अनन्तरम् अन्वयः यदि दिवि सूर्यसहस्रस्य भाः युगपत् उत्थिता भवेत् सा महात्मनः तस्य भासः सदृशी स्यात् इत्येव पदार्थः यदि चेत् दिवि आकाशे सूर्यसहस्रस्य आदित्यसहस्रस्य भाः कान्तिः युगपत् सद्यः उत्थिता भवेत् उद्गता स्यात् सा कान्तिः महात्मनः महानुभावस्य तस्य नारायणस्य भासः कान्तेः सदृशी तुल्या स्यात् भवेत् इत्येव भवति अनन्तरं तात्पर्यः आकाशे यदि युगपदेव सहस्रं सूर्याः उत्थिताः स्युः तर्हि तेषां या कान्तिः स्यात् सा कान्तिः महानुभावस्य तस्य नारायणस्य कान्तेः तुल्या भवेत् समानः भवेत् इत्येव अनन्तरं दिवि अत्र अन्तरिक्षे तृतीयस्यां वा दिवि सूर्याणां सहस्रं सूर्यसहस्रम् इति तस्य युगपदुत्थितस्य सूर्यसहस्रस्य या युगपदुत्थिता भाः सा यदि सदृशी स्यात् तस्य महात्मनः विश्वरूपस्यैव भासः यदि वा न स्यात् ततः विश्वरूपस्यैव भाः अतिरिच्यते इति अभिप्रायः इत्येव भाष्यः भवति इदानीं श्लोकः दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भासदृशी सा स्यात् भासस्तस्य महात्मनः हरिः ओम् दिवि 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 सूर्यसहस्रस्य सूर्यसहस्रस्य भवेत् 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 युगपत् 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 उत्थिता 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 यदि यदि यदि
भाः बाह बाह सदृशी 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 सा स्यात् का स्यात् सा स्यात् भासः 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 तस्य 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 महात्मनः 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 दिवि सूर्यसहस्रस्य दिवि सूर्यसहस्रस्य दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता भवेत् युगपदुत्थिता भवेत् युगपदुत्थिता यदि भाससदृशी सा स्यात् यदि बाह सदृशी सा स्यात् यदि बाह सदृशी सा स्यात् भासस्तस्य महात्मनः भासस्तस्य महात्मनः भासस्तस्य महात्मनः सम्यक् दिवि सूर्यसहस्रस्य दिवि सूर्यसहस्रस्य दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता भवेत् युगपदुत्थिता भवेत् युगपदुत्थिता यदि भाससदृशी सा स्यात् यदि भाससदृशी सा स्यात् यदि भाससदृशी सा स्यात् भासस्तस्य महात्मनः भासस्तस्य महात्मनः भासस्तस्य महात्मनः दिवि सूर्यसहस्रस्य दिवि सूर्यसहस्रस्य दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता भवेत् युगपदुत्थिता भवेत् युगपदुत्थिता यदि भाससदृशी सा स्यात् यदि भाससदृशी सा स्यात् यदि भाससदृशी सा स्यात् भासस्तस्य महात्मनः भासस्तस्य महात्मनः भासस्तस्य महात्मनः दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता दिवि सूर्यसहस्रस्य भवेत् युगपदुत्थिता दिवि सूर्यसहस्रस्य भवेत् युगपदुत्थिता यदि भाससदृशी सा स्यात् भासस्तस्य महात्मनः यदि भाससदृशी सा स्यात् भासस्तस्य महात्मनः यदि भाससदृशी सा स्यात् भासस्तस्य महात्मनः दिवि सूर्यसहस्रस्य भवेत् युगपदुत्थिता यदि भाससदृशी सा स्यात् भासस्तस्य महात्मनः दिवि सूर्यसहस्रस्य भवेत् युगपदुत्थिता यदि भाससदृशी सा स्यात् भासस्तस्य महात्मनः दिवि सूर्यसहस्रस्य सगा नास्ति सः सख दिवि सूर्यसहस्रस्य भवेत् युगपदुत्थिता यदि भाससदृशी सा स्यात्
भासस्तस्य महात्मनः दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भासदृशी सा स्यात् भासस्तस्य महात्मनः दिवि सूर्यसहस्रस्य भवेत् slowly वदतु दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थितः यदि इतः नास्ति भवेद्युगपदुत्थिता यदि सदृशी सा स्यात् सदृर् नास्ति सदृशी सा स्यात् भासस्तस्य महात्मनः दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि सदृशी सा स्यात् भासस्तस्य महात्मनः अत्र दिवि नास्ति दिवि रस्व दिवि ओके दिवि सदृ एतद् ऋ सदृशी प्राक्टिस् करोतु ओके थैंक यू दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भासदृशी सा स्यात् भासस्तस्य महात्मनः दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भासदृशी सा स्यात् भासस्तस्य महात्मनः दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भासदृशी सा स्यात् भासस्तस्य महात्मनः दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भासदृशी सा स्यात् भासस्तस्य महात्मनः श्लोकः तत्रैकस्थं जगत्कृत्स्नं प्रविभक्तमनेकधा अपश्यद्देवदेवस्य शरीरे पाण्डवस्तदा तत्रैकस्थं जगत्कृत्स्नं प्रविभक्तमनेकधा अपश्यद्देवदेवस्य शरीरे पाण्डवस्तदा तत्रै ऐ त्र रेप अपि अस्ति कस् सकार थ अत्र महाप्राणं तकार अनुस्वारानन्तरं जकार अस्ति अतः परसवर्णः भवति अत्र तत्रैकस्थं जगत् इति भवति जगत् अत्र तकार ककार ऋकार जगत् कृत्स्नं तकार सकार नकार अनुस्वार जगत् कृत्स्नं कृत् स्नम् इत्येव धा महाप्राणः धा महाप्राणः अत्र दे अपश्यद्दे डबल द अपश्यद्दे अनन्तरं पाण्ड नकार एतद् पाण्डव पाण्डवस् तदा इत्येव अनन्तरं पदच्छेदः एवमस्ति तत्र एकस्थं जगत् कृत्स्नं प्रविभक्तम् अनेकदा अपश्यत् देवदेवस्य शरीरे पाण्डवः
तदा इत्येव। अनन्तरम् अन्वयः एवमस्ति अत्र। तदा पाण्डवः देवदेवस्य तत्र शरीरे अनेकधा भक्तं कृत्स्नं जगत् एकस्थम् अपश्यत् इत्येव भवति। अनन्तरं पदार्थः तदा तदानीम् इति पाण्डवः अर्जुनः देवदेवस्य हरेः तत्र तस्मिन् शरीरे देहे अनेकधा बहुधा प्रविभक्तं पृथक् भूतं कृत्स्नं सकलं जगत् भुवनम् एकस्थम् एकस्मिन् स्थितम् इत्येव। अनन्तरम् अपश्यत् दृष्टवान् इत्येव भवति। तात्पर्यमेवं तदा अर्जुनः हरेः तस्मिन् शरीरे बहुधा विभक्तं सकलमपि जगत् एकत्र एव वर्तमानम् अपश्यत् इत्येव भवति। अनन्तरम् अत्र तत्र तस्मिन् विश्वरूपे एकस्मिन् स्थितम् एकस्थं जगत् कृत्स्नं प्रविभक्तम् अनेकधा देवपितृमनुष्यादिभेदैः अपश्यत् दृष्टवान् देवदेवस्य हरेः शरीरे पाण्डवः अर्जुनः तदा इत्येव। अनन्तरम् अत्र श्लोकः इदानीं तत्रैकस्थं जगत्कृत्स्नं प्रविभक्तमनेकधा अपश्यत् देवदेवस्य शरीरे पाण्डवस्तदा अल्पप्राणायाम। राम राम भगिनी। तत्र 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 एकस्थम् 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 जगत् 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 कृत्स्नं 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 प्रविभक्तं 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 अनेकधा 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 अपश्यत् अपश्यद् अपश्यद् दकरण तकार अपश्यत् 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 देवदेवस्य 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 शरीरे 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 पाण्डवः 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 तदा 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 तत्रैकस्थं जगत्कृत्स्नं तत्रैकस्थं जगत्कृत्स्नं तत्रैकस्थं जगत्कृत्स्नं प्रविभक्तमनेकधा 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 अपश्यद्देवदेवस्य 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 शरीरे पाण्डवस्तदा शरीरे पाण्डवस्तदा शरीरे पाण्डवस्तदा तत्रैकस्थं जगत्कृत्स्नं तत्रैकस्थं जगत्कृत्स्नं तत्रैकस्थं जगत्कृत्स्नं प्रविभक्तमनेकधा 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 अपश्यद्देवदेवस्य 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 शरीरे पाण्डवस्तदा शरीरे पाण्डवस्तदा शरीरे पाण्डवस्तदा तत्रैकस्थं जगत्कृत्स्नं तत्रैकस्थं जगत्कृत्स्नं तत्रैकस्थं जगत्कृत्स्नं प्रविभक्तमनेकधा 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 अपश्यद्देवदेवस्य
अपश्यद्देवदेवस्य शरीरे पाण्डवस्तदा शरीरे पाण्डवस्तदा तत्रैकस्थं जगत्कृत्स्नं प्रविभक्तमनेकधा तत्रैकस्थं जगत्कृत्स्नं प्रविभक्तमनेकधा तत्रैकस्थं जगत्कृत्स्नं प्रविभक्तमनेकधा अपश्यद्देवदेवस्य शरीरे पाण्डवस्तदा अपश्यद्देवदेवस्य शरीरे पाण्डवस्तदा अपश्यद्देवदेवस्य शरीरे पाण्डवस्तदा तत्रैकस्थं जगत्कृत्स्नं प्रविभक्तमनेकधा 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 अपश्यद्देवदेवस्य शरीरे पाण्डवस्तदा तत्रैकस्त्वं जगत् स्तन् तत्रैकस्थं जगत् तकार सकार तकार कस्ता तत्रैकस्त्वं जगत्कृत्स्नं प्रविभक्तमनेकधा अपश्यद्देवदेवस्य शरीरे पेश्य नास्ति वस्य देवदेवस्य शरीरे पाण्डवस्तदा तत्रैकस्थं जगत्कृत्स्नं प्रविभक्तमनेकधा अपश्यद्देवदेवस्य शरीरे पाण्डवस्तदा तत्रैकस्थं जगत्कृत्स्नं प्रविभक्तमनेकधा अपश्यद्देवदेवस्य एकदा द मनेकधा प्रविभक्तमनेकधा अनेकधा प्रविभक्तम. So how to pronounce this one? Pravibhaktam anekata. Aneka kakara. Ka dha. Pravibhaktam anekata. Ta nasti. Mahaprana dha. Alpaprana dha janate kila. Tadavariti Mahaprana dha. Pravibhaktam anekata. Apashyadevadevasya शरीरे पाण्डवस्तदा तत्रैकस्थं जगत्कृत्स्नं प्रविभक्तमनेकधा अपश्यद्देवदेवस्य शरीरे पाण्डवस्तथा. अत्र देव वदति किल दकार दे अल्पप्राण दकार अत्र
का धा पश्यति महाप्राण धकार फर्स्ट दकार सेकंड दकार पश्यत् अपश्यत् ओके अपश्यत् देवदेवस्य शरीरे पाण्डवस्तथा एतत् सम्यक् अस्ति द्वितीयपङ्क्ति अस्ति किल तत् सम्यक् नास्ति क एतद् ककार अस्ति एतद् धकार ओके तत्रैकस्थं जगत्कृत्स्नं प्रविभक्तमनेकधा अपश्यद्देवदेवस्य शरीरे पाण्डवस्तथा तत्रैकस्थं जगत्कृत्स्नं प्रविभक्तमनेकधा अपश्यद्देवदेवस्य शरीरे पाण्डवस्थदा वस्था महाप्राणमास्तु अल्पप्राण एव पाण्डवस्तदा पाण्डवः तदा इत्येव भवति पाण्डवस्तदा अभवत् वा एकवारं वदतु सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय दर्शयामास पार्थाय परमं रूपमैश्वरम् परमं रूपमैश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोत्यधायुतम् था अल्पप्राण था युतम् युतम् दिव्यमाल्याम्बरदम् दिव्यगन्धानुलेपनम् सर्वस्तन्यमयं देवम् अनन्तं विश्वतोमुखम् दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भासदृशी सा स्यात् भासस्तस्य महात्मनः दिवि तत्रैकस्थं जगत्कृत्स्नं प्रविभक्तमनेकधा अपश्यद्देवदेवस्य शरीरे पाण्डवस्तदा समापयामः संजय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यतायुधम् दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवम् अनन्तौ विश्वतोमुखम् दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता
यदि भाससदृशी सा स्यात् भासस्तस्य महात्मनः तत्रैकस्थाञ्जगत्कृत्स्नं प्रविभक्तमनेकधा अपश्यद्देवदेवस्य शरीरे पाण्डवस्तदा यत्र योगेश्वरः कृष्णः यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिः ध्रुवा नीतिर्मतिर्मम सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी लोकोऽयं क्षोभरहितः ब्राह्मणाः सन्तु निर्भयाः स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु। धन्यवादः सर्वेभ्यः।